यथा प्रधानं भगवान् इति भक्त्या स्तुतो मया यन्न ब्रह्मादयो देवा विदुस्तत्त्वेन नर्षयः स्तोत्रव्यमर्च्यं वन्दे अनुषा छंदस् चेंज आगुत्ते स्तोत्रव्यमर्च्यं वन्द्यञ्च स्तोत्रव्यमर्च्यं वन्द्यञ्च कस्तोष्यति जगत्पतिम् जगत्पतिं भक्त्या त्वेवं पुरस्कृत्य मया यज्ञोपतिर्विभुः ततोऽभ्यनुज्ञां सम्प्राप्य स्तुतो मतिमताम्बरः शिवमेभिस्तुवन् देवम् नामभिः पुष्टिवर्धनैः नित्ययुक्तः शुचिर्भक्तः प्राप्नोत्यात्मानमात्मना एतद्धि परमं ब्रह्म परं ब्रह्माधिगच्छति ऋषयश्चैव देवाश्च स्तुवन्त्येतेन तत्परम् स्तूयमानो महादेवः पुष्यते नियतात्मभिः भक्तानुकम्पी भगवान् आत्मसंस्थाकरो विभुः तथैव च मनुष्येषु ये मनुष्याः प्रधातनः प्रधानतः आस्तिकाः श्रद्धधानाश्च बहुभिर्जन्मभिस्तवैः भक्त्या ह्यनन्यमीशानम् परं देवं सनातनम् कर्मणा मनसा वाचा भावेनामित तेजसः शयानाजाग्रमाणाश्च
वज्रन्नुपविशंस्तथा नुपविशंस्तथा वज्रन्नुपविशंस्तथा उन्निषन्निमिषंश्चैव निमिषंश्चैव उन्निषन्निमिषंश्चैव चिन्तयन्तः पुनः पुनः शृण्वन्तः श्रावयन्तश्च कथयन्तश्च ते भवम् स्तुवन्तं स्तूयमानाश्च पुष्यन्ति च रमन्ति च जन्मकोटिसहस्रेषु नाना संसारयोनिषु दन्तयोर्विगतपापस्य भवे भक्तिः प्रजायते उत्पन्ना च भवे भक्तिः अनन्या सर्वभावतः भाविनः कारणे चास्य सर्वयुक्तस्य सर्वथा एतद्देवेषु दुष्प्रापम् मनुष्येषु न लभ्यते निर्विघ्नानिश्चला रुद्रे भक्तिरव्यभिचारिणी तस्यैव च प्रसादेन भक्तिरुत्पद्यते नृणाम् येन यान्ति परां सिद्धिम् तद्भावगतचेतसः ये सत्त्वभावानुगताः प्रपद्यन्ते महेश्वरम् प्रपन्नवत्सलो देवः संसारात् तान् समुद्धरेत् संसारात् तान् एवमन्ये विकुर्वन्ति देवाः संसारमोचनम् मनुष्याणामृते देवम् नान्या शक्तिस्तपोबलम् इति तेनेन्द्रकल्पेन भगवान् सदसत्पतिः कृत्तिवासास्तुतः कृष्णा तण्डिना शुभबुद्धिना
स्तवमेतं भगवतो ब्रह्मा स्वयमधारयत् गीयते च स बुद्धेता गीयते च स बुद्धे ब्रह्मा शङ्करसन्निधौ इदं पुण्यं पवित्रं च सर्वदा पापनाशनम् योगदं मोक्षदं चैव स्वर्गदं तोषदं तथा पठन्ते य एका भक्त्यतु शङ्करं यागति साङ्ख्ययोगानां व्रजन्त्येतां गतिं तदा स्तवमेतं प्रयत्नेन सदा रुद्रस्य सन्निधौ अब्दमेकं चरेद्भक्तः प्राप्नुयादीप्सितं फलम् एतद्रहस्यं परमम् ब्रह्मणो हृदि संस्थितम् ब्रह्मा प्रोवाच शक्राय शक्रः प्रोवाच मृत्यवे मृत्युः प्रोवाच रुद्रेभ्यो रुद्रेभ्यस्तण्डिमागमत् महता तपसा प्राप्ता दण्डिना ब्रह्मसत्मनि दण्डिः प्रोवाच शक्राय दण्डिः प्रोवाच शुक्राय गौतमाय च भार्गवः वैवस्वताय मनवे गौतमः प्राह माधव नारायणाय साध्याय समाधिष्ठाय धीमते यमाय प्राह भगवान् साध्यो नारायणोच्युतः नाचिकेताय भगवान् अह वै स्वतो यमः आह वै स्वतो यमः
आहवैव स्वतो यमः मार्कण्डेयाय वार्ष्णेय नाचिकेतोऽभ्यभाषत मार्कण्डेयान्मया प्राप्तो नियमेन जनार्दन तवाप्याहाममित्रज्ञा स्तवं स्वर्गमारोग्यमायुष्यम् धन्यं वेदेन संमितम् नास्य विघ्नं विकुर्वन्ति दानवा यक्षराक्षसाः पिशाचायातु धानावा गुह्यका भुजगा अपि गुह्यका भुजगा यः पठेत् श्रुतिः प्रार्था यः पठेत् श्रुतिः ब्रह्मचारी जितेन्द्रियः अभग्नयोगो वर्षन्तु सोऽश्वमेधफलं लभेत् इति शिवसहस्रनामस्तोत्रं सम्पूर्णम् ಅದು ಬೇಕಾದ್ರೆ ಹೇಳ್ಕೋಬೋದು ಮಹಾಭಾರತದಲ್ಲಿ ಬರುತ್ತಿದ್ದೋ